पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधिः स किलमस्य रूपम् सत्यव्रतस्य द्रविडादिभर्तोर्नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्रम् जले त्वाम् चकितम् विलोक्य निन्येऽम्बुपात्रेण मुनिः स्वगेहम् स्वल्पैरहोभिः कलशीम् च कूपम् वापीम् सरश्चानशिषे विभो त्वम् योगप्रभावाद् भवदाग्नयैव नीतस्ततस्त्वम् मुनीनापयोधीम् पृष्टो मुना कल्पति दृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधार परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् यद्गूर्णमानः शरणम् ययौ ताम् धराम् त्वदादेशकरीमवाप्ताम् नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जुषाकृतिम् योजनलक्षदीर्घाम् दधानमुच्चैस्तरतेजसम् त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिम् बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोऽन्वरेण तेन ज्ञानम् परम् चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्ताप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् मनुमादधानः क्रोधात् हयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसं तम् निपात्य दैत्यम् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे